करो। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं वयम् इदानीं सप्तम्यास्त्रल् इति सूत्रं दृष्टवन्तः ह्यः। सप्तम्यास्त्रल् इति सूत्रपर्यन्तं सप्तम्यास्त्रल् इति सूत्रम् अहं तत् 1957 सप्तम्यास्त्रल् इति सूत्रमत्र दृश्यते। केवलं कौतुकार्थं ह्यः दृष्टवान्, इतोपि कति सूत्राणि सन्ति इति। तर्हि मया ज्ञातम् 80+ सूत्राणि इतोपि पठनीयानि सन्ति अस्मिन् प्रकरणे। तदनन्तरं तद्धितप्रकरणं समाप्तं भवति। तर्हि अहं चिन्तितवान् 20 दिनाभ्यन्तरे 20 दिनेषु वयम् एतत् समापयामः। अत्यधिकं 20 दिनानि, नवम्बर् मासस्य प्रथमसप्ताहे एतत् समापनीयम्। यदि भगवतः कृपया अनारोग्यम् इत्यादिकं न भवति चेत्। सप्तम्यास्त्रल् इति सूत्रम्। तर्हि अद्य तदनन्तरसूत्रं पश्यामः। तर्हि तत्र उदाहरणानि अपि अस्माभिः दृष्टं। कुत्र, यत्र, तत्र, बहुत्र इत्यादि उदाहरणानि अस्माभिः दृष्टानि। तदनन्तरं पुनः इदमोहः इति अग्रिमं सूत्रम्। इदमोहः, इदमः त्रल् अपवादः अस्ति एषः। सप्तम्यास्त्रल् इति सूत्रस्य अपवादसूत्रमस्ति एतत्। सप्तम्यास्त्रल् इति सूत्रस्य अपवादसूत्रम् अस्ति। सप्तम्यास्त्रल् इति सूत्रे वयं सप्तम्यर्थे त्रल् प्रत्ययः दृष्टः। तर्हि तस्य अपवादरूपेण त्रलः अपवादः। इदमः हः सप्तम्याः इति अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति सर्वे अधिकाराः यथा पूर्वं प्रवर्तन्ते। तत्र एवमस्ति। इदं शब्दात् सप्तम्यन्तात् ह प्रत्ययः स्यात् इत्यर्थः। इदं शब्दात् सप्तम्यन्तात्, इदं शब्दात् सप्तम्यन्तात् किं भवति? तत्र यदा इदं शब्दस्य सप्तम्यन्तं नाम किं भवति? इदं शब्दः, इदं शब्दस्य सप्तमी इत्युक्ते अस्मिन्, अस्मिन् इति भवति। तत्र इदमोहः भवन्तः द्रष्टुं शक्नुवन्ति। तत्र मनोरमायाम् अस्ति, पश्यतु। इदं शब्दात् सप्तम्यन्तात् ह प्रत्ययः स्यात् इत्यर्थः। सप्तम्यन्तात् ह प्रत्ययः स्यात् इत्यर्थः। तर्हि इदं शब्दात् सप्तम्यन्तात् इत्युक्ते अस्मिन् इत्यर्थे ह प्रत्ययः भवति इदं शब्दात्। तत्र किमस्ति? इदं शब्दः, इदं शब्दात् इदं शब्दात् ङि प्रत्ययः, अर्थात् सप्तमी दर्शयितुम् इदं ङि ह प्रत्ययः त्रल् इत्यस्य अपवादः एषः। त्रल् इत्यस्य स्थाने तत्र किं भवति? तत्र एकनिमेषः, मम लैट् समस्या अस्ति अत्र।
हाँ, तर्हि तत्र इदं शब्दः इदं शब्दात् ङि हा ङि इत्यस्य सुबोधातु प्रातिपदिकयोः इति लोपः भवति। इदं ङि इति भवति। इदं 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 हा इति भवति। इदमः इष् इति वयं स्मरामः। इदमः इष् इति इष् इति आदेशः भवति। सर्वादेशः भवति। शकारः इत् अस्ति अनेकाल्चित् सर्वस्य। तर्हि इदम् इत्यस्य स्थाने इ इति भवति। तदनन्तरं ह इति प्रत्ययः भवति। तर्हि इह इति रूपं भवति। इह इह इति शब्दः प्रसिद्धः शब्दः, वयं जानीमः। तर्हि इदम् इति इह इति शब्दस्य निष्पत्तिः एवं भवति। इदं शब्दः, इदं शब्दात् इदमोहः इति ह प्रत्ययः, इदम् इत्यस्य स्थाने इष् इति आदेशः। तर्हि इष् इति आदेशः सर्वादेशः भवति। इ इति आगच्छति तत्र इदम् इत्यस्य स्थाने इ प्लस् ह इह इति रूपं भवति। अव्ययमस्ति, अव्ययमस्ति इति कृत्वा तत्र इह इत्येव तिष्ठति। किमो अत् इति अग्रिमं सूत्रम्। किमोत् इति किमः अत् इति द्विपदं सूत्रम्। किमः अत् इति द्विपदं सूत्रम्। किमः अत् इति द्विपदं सूत्रम्। तत्र किमः अत् सप्तम्याः इति अनुवर्तते। सप्तम्याः इति अनुवर्तते। तद्धिताः ञा प्रातिपदिकात् प्रत्ययः सर्वं भवति। वा ग्रहणम् अपकृष्यते। वा ग्रहणं भवति। तत्र सप्तम्यान्तात् किमः, सप्तम्यन्त किं कस्मिन् इत्यर्थे। तस्मिन् कस्मिन् सप्तम्यन्तात् किमः इत्युक्ते कस्मिन् इत्यर्थः। सप्तम्यन्तात् किमः अत् वा स्यात् विकल्पेन स्यात् इत्यर्थः। किमः सप्तम्यन्तात् किमः किम् इति शब्दात् अत् इति शब्दः भवति। अत् अत् इति शब्दः तत्र विकल्पेन भवति। पक्षे त्रल् भवति। विकल्पेन त्रल् भवति इति अत् न अत्तभावपक्षे त्रल् भवति इति तत्र सूत्रस्य अर्थः। सप्तम्यन्तात् वाह छन्दसि इत्युत्तरसूत्रात् वस्तुतः अत्र अनुवृत्तिः नास्ति, अपकर्षणं भवति, अपकृष्यते। तत्र वाह छन्दसि इति अग्रिमं सूत्रमस्ति 5.3.13। तत्र इदानीम् एतद् वस्तुतः 12तमं सूत्रं। 13तमसूत्रात् तत् क्वाति इति सूत्रानन्तरं दृश्यते। क्वाति इति तत् प्रासङ्गिकम् एकं सूत्रम् आगतमस्ति सप्तमाध्यायस्य। तदनन्तरसूत्रमस्ति पञ्चमाध्यायस्य तृतीयपादस्य 13तमं सूत्रम्। वाह च छन्दसि। तस्मात् सूत्रात् वा इति अनुवर्तते, अपकृष्यते, अपकर्षणं भवति। उत्तरसूत्रात् स्वीक्रियते चेत् अपकर्षणम् इति भवति। पूर्वसूत्रात् स्वीकरोति चेत् अनुवर्तनम् इति भवति। तर्हि अत्र अपकृष्यते, वा इति अपकृष्यते। तर्हि सूत्रार्थः एवं भवति। तत्र किं भवति? अपकर्षे व्याख्यानमेव शरणम् इति मनोरमाकारः। अत्प्रत्यये तकारः इत् भवति, अ इति अवशिष्यते। सूत्रार्थः तु मनोरमायाः आवश्यकता नास्ति, सिद्धान्तकौमुद्यामेव दत्तमस्ति। सप्तम्यन्तात् किमः अत् वा स्यात् इति सूत्रार्थः। सूत्रार्थः सरलः स्पष्टः। तेन कारणेन वयम् अग्रे गच्छामः। अग्रिमसूत्रोत्तरम् एतस्यापि उदाहरणं मिलित्वा भवति। कारणम् एतस्य कृते इतोपि सप्तमाध्यायस्य एकस्य सूत्रस्य अपि प्रवृत्तिः भवति। अत्र प्रसङ्गवशात् तं सूत्रम् अत्र उपस्थापयति आचार्यः। क्व क्वाति इति सूत्रम्, प्रासङ्गिकं सूत्रं क्वाति। क्व
अति इति द्विपदं सूत्रम्। क्व अति इति द्विपदं सूत्रम्। क्व अति इति द्विपदं सूत्रम्। तत्र किमः इति अनुवर्तते। किमः कः इति सूत्रं वयम् इतः पूर्वं दृष्टवन्तः अस्मिन्नेव प्रकरणे। किमः कः इति सूत्रम् अत्र तस्मात् सूत्रात् किमः इति अनुवर्तते। विभक्तौ इति अनुवर्तते। अष्टन आविभक्तौ इति सूत्रं तस्मिन्नेव प्रकरणे अस्ति, सप्तमाध्याये द्वितीयपादे। तर्हि अष्टन आविभक्तौ इति सूत्रात् आ न विभक्तौ इति अनुवर्तते। विभक्ति प्रत्यये परे इत्यर्थः। किमः क्वादेशः स्यात् अति अत् प्रत्यये परे। किमः क्व इति आदेशः भवति किं परे अत् प्रत्यये परे इत्यर्थः सूत्रार्थः। किं शब्दस्य स्थाने किं भवति क्व इति आदेशः भवति। क्व इति प्रयोगः अस्ति कुत्र इत्यर्थे। भवान् क्व इति भवान् क्व गच्छति, भवान् कुत्र गच्छति इत्यर्थे भवान् क्व गच्छति इत्यपि प्रयोगः अस्ति। तर्हि तस् क्व इति प्रयोगः अल्पः दृश्यते। अल्पः प्रयोगं कुर्वन्तः वयं कुर्मः चेदेव दृश्येत न। संस्कृतेन व्यवहारः एव नास्ति चेत् पुनः कथं तत् श्रोतुं शक्नुमः। अल्पः श्रूयते इति अर्थः एव नास्ति, संस्कृतमेव अल्पः श्रूयते। तर्हि किमः क्वादेशः स्यात् इति। तर्हि क्व तत्र किम् इति शब्दः, किम् इति शब्दः किं तस्माद् नी प्रत्ययः तु भवति सप्तम्यन्तं दर्शयितुं। तेन कारणेन तद् विशिष्टं नास्ति, तद् भवन्तः जानन्ति इदानीं। किम् अत्, किम् अत्, अत् इत्यस्य तकारस्य लोपः। तर्हि किम् आ। तर्हि अत् प्रत्यये परे क्वाति इति सूत्रेण किम् इत्यस्य स्थाने क्व इति आदेशः भवति। अनेकाल् अस्ति, सर्वादेशः भवति। क्व इति भवति। किम् इत्यस्य स्थाने क्व, अनन्तरम् अ इति प्रत्ययः। अ इति प्रत्ययः। तर्हि तत्र कथं भवति। क्व आ इति भवति चेत् यस्य इति च इति सूत्रेण क्व इत्यस्य अन्तिम अकारस्य लोपः। तर्हि क्व आ, क्व इति रूपं भवति। अव्ययमस्ति, तेन कारणेन तत्र सुप्रत्ययस्य लोपः इत्यादिकं यथा पूर्वं भवति। अस्तु, तदनन्तरं पक्षे त्रल् तद्वयं जानीमः, वयं ह्यः अपि दृष्टवन्तः। तद् रूपं कुत्र इति रूपं तु वयं ह्यः अपि दृष्टवन्तः। अत्र अस्मिन् प्रकरणे कुत्र इति सप्तम्यास्त्र इति त्रल् भवति। अत्र त्रल् भवति चेत् किम् इत्यस्य स्थाने कु आदेशः भवति। कु आदेशः भूत्वा किम् इत्यस्य स्थाने कु कुत्र इति रूपं भवति। तद्रूपं वयं ह्यः दृष्टवन्तः इति कृत्वा अग्रे गच्छामः। वाह च छन्दसि इति सूत्रं। वस्तुतः एतस्य सूत्रस्य अत्र किमर्थम् आचार्यः दत्तवान् इति न जानामि। वस्तुतः एतद् प्रकरणेन सम्बन्धी सूत्रमस्ति। वैदिकप्रक्रियायां वस्तुतः एतस्य योग्यता अस्ति, परन्तु सन्दर्भवशात् अहं चिन्तयामि तत् अपकर्षणम् अस्ति इति कृत्वा आचार्यः अत्र दत्तवान् स्यात्। वा इति शब्दस्य अपकर्षणम् अस्ति खलु अत्र, तेन कारणेन। अन्यथा एतत्तु वस्तुतः किमस्ति, वैदिकी प्रक्रियया सह सम्बन्धितः अस्ति। तत् केवलं वा अपकर्षणम् अस्ति इति कृत्वा अत्र दत्तं स्यात्, अन्यथा एतत् भिन्न वैदिकप्रक्रिया मध्ये एव स्थापयति स्म। अस्तु, नाम अग्रे गच्छामः। वाह च छन्दसि चत्वारि पदानि सन्ति। वा ह च छन्दसि इति चत्वारि पदानि सन्ति। किमः इति अनुवर्तते।
सप्तम्याः इति अनुवर्तते तथिताः ज्ञाप्रातिपदिकात् इत्यादि यथा पूर्वम् अधिकारः। अस्तु, तर्हि तत्र हा इति लुप्तप्रथमाकम् इति उक्तं। हा इति अत्र उक्तमस्ति। हा इति लुप्तप्रथमाकं किमः सप्तम्यन्तात् ह प्रत्ययः स्यात् इति सूत्रार्थः। किमः सप्तम्यन्तात् ह प्रत्ययः स्यात्। तत्र किमः किं शब्दस्य सप्तम्यन्तात् किं भवति? ह प्रत्ययः स्यात् इत्यर्थः। चकारबलात् अत् त्रल् च, अत्र चकारः अस्ति। चकारग्रहणेन यत् किं ज्ञातव्यं? तत्र वा चग्रहण चात् चात् इत्युक्ते चग्रहणात् चकारग्रहणात् अत्तपि भवति त्रल्लपि भवति। तेन कारणेन रूपत्रयं भवति। तत्र हकारः भवति चेत् कुह इति रूपं भवति। अत् भवति चेत् पूर्वोक्तप्रकारेण क्व इति रूपं भवति। तदनन्तरं पुनः त्रल् भवति चेत् पुत्र इति भवति। एवं त्रिधा रूपाणि भवन्ति अत्र। तत्र परन्तु अत्र विशिष्टं हकारस्य एव द्रष्टव्यम्, अन्य सर्वम् अस्माभिः पूर्वमुक्तम् इति कृत्वा तत्र कुह स्थः इति, युवां कुह स्थः इति वाक्यं। युवां कुह स्थः मध्यमपुरुष द्विवचनं। कुह स्थः इति तद् दर्शयितुं कुत्र स्थः इति अर्थः। कुह स्थः इत्युक्ते कुत्र स्तः, परन्तु एतत् लौकिकसंस्कृते एतस्य प्रयोगः नास्ति। एतस्य प्रयोगः छन्दसि भवति। तेन कारणेन एषः प्रयोगः तु लोके न श्रुतः स्यात्। कुह वेदेषु दृश्यते। यदा भवन्तः ऋग्वेदादिकं पठन्ति तत्र अयं शब्दः दृश्यते। तत्र किमस्ति? कुहस्थः युवां कुह जग्मधुः, कुह जग्मधुः इति। कुत्र गतवन्तौ इत्यर्थे कुह जग्मधुः इति प्रयोगः। अस्तु, तत्र किमपि नास्ति। किम् इति शब्दः कस्मिन् इत्यर्थे, कस्मिन् इत्यर्थे किं नसि किं नि तस्मात् हा। किमः तत्र कुतिहोः इति सूत्रेण, कुतिहोः इति सूत्रेण किम् इत्यस्य स्थाने कु इति आदेशः भवति। कु कुः। एततस्त्रतसो स्त्रतसौ च अनुदात्तौ इति अग्रिमं सूत्रम्। एततः त्रतसौ, एततः त्रतसोः त्रतसौ च अनुदात्तौ इति पदच्छेदः। एततः त्रतसौ त्रतसोः त्रतसौ च अनुदात्तौ इति तत्र सूत्रमस्ति। अन्वादेशविषयः। अन्वादेशविषयः नाम पूर्वोक्तवाक्यस्य तत्र पुनः तस्मिन्नेव सन्दर्भे वयं किमपि वदामः चेत् तस्य वस्तुतः अन्वादेशः इति वदति। तमेव सन्दर्भं यदा अन्वादेशः इति वयं हलन्तपुल्लिङ्गप्रकरणे पठितवन्तः।
यदा अहम आवां वयम् इत्यत्र मां मा आवां नौ अस्मान् नः इति तत्र सर्वत्र यत्र अन्वादेशः भवति तत्र अस्य प्रयोगः भवति इति। प्रथमं वाक्ये माम् इति प्रयोगः न भवति, मा इति प्रयोगः न भवति। एकवारं माम् इति प्रयोगं कृत्वा तदनन्तरं तस्य अन्वादेशः भवति अन्यत्र अग्रिमे वाक्ये, तर्हि तत्र मा इति प्रयोगः भवति, तद् अन्वादेशः इति भवति। तमेव सन्दर्भम् अग्रे सन्दर्भे अग्रे प्रतिपादयति चेत् अन्वादेशः इति चेत् उदाहरणं रामः वनं गच्छति, सः 14 वर्षानन्तरम् आगमिष्यति इत्यत्र सः इति यद् दृश्यते सः अन्वादेशः। कस्य अन्वादेशः? रामः इत्यस्य अन्वादेशः तत्र। अर्थात् तथैव स एव सन्दर्भं वयम् अग्रे गच्छामः इत्यर्थः। तर्हि अन्वादेशविषये किं भवति? एततः अस्य स्यात्, स च अनुदात्तः किं परे? त्र तसोः परतः, तौ च अनुदात्तौ स्तः। अनुदात्तविधिरपि अस्ति अत्र। अन्वादेशविषयः यत्र भवति तत्र एतशब्दस्य स्थाने अश् इति आदेशः स्यात्, सः अश् आदेशः अनुदात्तः स्यात्। अनन्तरं निमित्तं किं स्यात्? त्र तसोः परतः, त्र इति प्रत्ययः परे अथवा तस् प्रत्यये परे। अनन्तरं तौ अपि प्रत्ययौ च अनुदात्तौ स्तः, तयोरपि प्रत्यययोः अनुदात्तविधिः अस्ति। तर्हि उभयत्र अनुदात्तविधिः अस्ति। तर्हि अन्वादेशविषयः एततः, तर्हि एतत् पूर्णविवरणार्थम् अन्वादेशे अनुदात्तः इति अनुवर्तते। अन्वादेशे अनुदात्तः इति इदमो अन्वादेशे इत्यस्मात् अन्वादेशे इति अनुवर्तते। अश अनुदात्त इति सूत्रात् अनुदात्त इति अनुवर्तते। अश अनुदात्त इति अनुवर्तते। किं किमस्ति? इदमो अन्वादेशे अन्वादेशे इति अश अनुदात्त इति द्वयम् अनुवर्तते। तत्र एवमस्ति। अन्वादेशविषये एततः अस्य स्यात्, एतदपि सन्दर्भानुसारं प्रासंगिकं सूत्रमस्ति। वस्तुतः अस्मिन् प्रकरणे नास्ति, तेन कारणेन अनुवृत्तौ भेदः। एतद् द्वितीयाध्यायस्य चतुर्थपादे 33तमं सूत्रम् एतत् सन्दर्भवशात् अत्र आगतमस्ति। तत्र पश्यतु, एतशब्दस्य अश् आदेशः इति विधेयांशः, अन्यत् सर्वम् अनुदात्तः, निमित्तं तु त्र अथवा तस्परे इति। पश्यतु कथं तस्य प्रयोगः भवति इति वयं पश्यामः। एतस्मिन् ग्रामे सुखं वसामः इति प्रथमं वाक्यम्। एतस्मिन् ग्रामे सुखं वसामः इति विषयः। तदनन्तरं तस्य अन्वादेशः, तमेव विषयं स्वीकृत्य अग्रे गच्छति। अतः अत्र अधीमहे, अत्र अधः अत्र अधीमहे, अतः इति एतशब्दस्य अशादिष्टम् अशादेशरूपम् अस्ति तत्र। कारण पूर्वविषयस्य अन्वादेशः अत्र अग्रे अनुवर्तते। पूर्वं किम् उक्तम्? एतस्मिन् ग्रामे सुखं वसामः, अत्र वासः सुखमस्ति, अतः तेन कारणेन अत्र अधीमहे, वयम् अत्र अध्ययनं कुर्मः, तत्र अत्र अधीमहे इति। अत्र इति शब्दः आगतः। अत्र इति त्र इति तत्र आगतः। पश्यतु, त्र परे इति अस्ति। तर्हि तस्मात् पुनः अग्रे पुनः अपि तस्य पुनरपि इतोपि अग्रे गच्छति। अतो न गन्तारः स्मः, अतो न गन्तारः स्मः। तत्र अतः न गन्तारः स्मः इति, वयम् इदानीम् इतः पुनः न गच्छामः। तर्हि अतो अत्र अधीमहे तः आरभ्य अतः न गन्ता स्मः पर्यन्तं यः अंशः अत्र अस्ति, सः अंशः अन्वादेशः, सः अंशः अन्वादेशः।
तर्हि तत्र त्र इति परम् अस्ति इति कृत्वा तत्र किम् अस्ति? त्र इति परम् अस्ति इति कृत्वा एतत् शब्दात् अश् भवति। एदम् अश् इति अश् इति सर्वादेशः भवति। सर्वादेशः भवति चेत् तत्र किं भवति? तत्र एतत् शब्दस्य स्थाने अ इति तत्र आदेशः भवति। एततः अश् इति आदेशः भवति। तदनन्तरं तप् प्रत्ययः भवति। तत्पूर्वम् आगतमस्ति। तस् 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 प्रत्ययः भवति। तस् प्रत्ययः भवति चेत् तत्र एतः इति रूपम्, अतः इति रूपं भवति। तर्हि त्र परे अथवा तस् परे इति उक्तम्। त्र परे अथवा तस् परे। अत्र तस् इति प्रत्ययः परे अस्ति। तस् इति प्रत्ययः परे अस्ति इति कृत्वा किं भवति? एतत् शब्दस्य अश् इति आदेशः। त्र इत्यस्य विषये वयं जानीमः। तत्पूर्वम् आगतमस्ति अत्र इत्यादि। अत्र अतः इति प्रयोगः भवति। अतः अत्र अधीमहे इति अस्ति। अतः न गन्तारः स्मः इति विषये उभयत्रापि अतः इति दृश्यते। तस् प्रत्यये परे अतः इति भवति। अतस् अतस् इति भवति। अतस् इति भवति चेत् पुनः सकारस्य सकारस्य ऋत्वे विसर्गे अतः इति रूपं भवति। तेन कारणेन इत्यर्थे एतस्मात् इति एतस्मात् इति अर्थे तत्र एवं प्रयोगः भवति। अतः अत्र अधीमहे, अतः न गन्तारः स्मः इति, न गन्ता स्मः इत्यादि प्रयोगः। तत्सर्वम् अन्वादेशः। तर्हि तावदेव वक्तव्यमस्ति। अन्वादेशविषये एततः अश्य स्यात् स च अनुदात्तः स्यात्। किं परे? त्र तस्, त्र परे, त्रै परे, तस् परे, तौ च अनुदात्तौ स्तः इति उक्तम्। एतस्मिन् ग्रामे सुखं वसामः, अतः अत्र अधीमहे। अतः इति अस्माकम् अन्वादेशविषयः अत्रत्य। अतः न गन्तारः स्मः इति द्वितीयः विषयः। उभयत्रापि अतः इति रूपम् एतेन प्राप्तम्। इतराभ्योऽपि दृश्यन्ते इति अग्रिमं सूत्रम्। इतराभ्यः अपि दृश्यन्ते। इदानीं वयं पञ्चम्यास्तसिल् इति पठितवन्तः, सप्तम्यास्त्रल् इत्यपि पठितवन्तः। पञ्चमी विभक्त्यर्थे सप्तमी विभक्त्यन्तादपि तसिल् आदेशः स्यात् इति वयं पठितवन्तः। पंचमी सप्तमीतर विभक्त्यन्तादपि तसिल आदयः दृश्यन्ते इति अग्रिमं सूत्रम्। अर्थः पंचमी पंचम्यास्तसिल् इति पंचम्यर्थे तसिल् वयं दृष्टवन्तः। सप्तम्यर्थे त्रल् अपि दृष्टवन्तः। परन्तु एते प्रत्ययाः अन्य विभक्तिषु अपि, अन्य विभक्त्यन्तादपि तत्र दृश्यते। एकनिमेषः। मम मुखे लैट् आयाति पृष्ठतः। पंचमी सप्तमीतर विभक्त्यन्तादपि तसिल आदयः दृश्यन्ते इति तत्र इदानीम् अग्रिम सूत्रस्य अर्थः। अन्य अर्थेषु अपि दृश्यते। तत् कथं भवति इति वयं पश्यामः। तत्र पंचमी सप्तमी इतर विभक्त्यन्तादपि
तसिलादयः दृश्यन्ते इति इतराभ्योऽपि दृश्यन्ते इति सूत्रस्य अर्थः। इतरशब्दस्य तत्र पंचमी सप्तमी भिन्ना इत्यर्थः। तत्र एवमस्ति पंचम्यन्त सप्तम्यन्त ततः भिन्न शब्देभ्यः तसिल् त्रल् इति पूर्वमुक्तं तद्विहाय एतस्य सूत्रस्य प्रभावेन पंचमी सप्तमी विभक्ति भिन्न शब्देभ्यः अपि तत्र किं भवति तसिल् अथवा त्रल् भवति इत्यर्थः। दृशिर्ग्रहणात् भवदादियोग एव दृश्यते इति ग्रहणमस्ति तत्र दृशिग्रहणात्। दृशिग्रहणात् इत्युक्ते तत्र दृशधातोः प्रयोगः कृतः। दृशधातोः प्रयोगः कृतः इति कृत्वा तत्र किं भवति दृशिः ग्रहणात् भवदादियोगे एव इति उक्तम्। भवदादियोगे एव भवति। दृश्यन्ते पदस्य प्रयोगकारणेन किं भवति भवदादि शब्दानां योगे भवति। तत्र किञ्चित् यदा आदरपूर्वकं वा तादृशार्थे एतस्य प्रयोगः भवति। सर्वत्र अयं प्रयोगः न भवति। तत्र पश्यतु उदाहरणं पश्यतु। तत्र स भवान् इति प्रयोगः अस्ति। सः भवान् इति प्रयोगः भवति। सः भवान् इत्यर्थे प्रथमा तत्र सः अस्ति। तस्मिन् अर्थे तस् प्रत्यय तसिल् प्रत्ययान्त शब्दः अपि भवति। ततः भवान् इत्यपि प्रयोगः अस्ति। तत्र भवान् इत्यपि प्रयोगः अस्ति। तत्र प्रथमार्थे अस्ति ततः अथवा तत्र विशेषण विशेष्यम् अस्ति। तत्र तत्र भवान् इति कस्मिन् अर्थे सः भवान् इत्यर्थे। एतद् वयं भाषणेषु सर्वं भवन्तः श्रुतवन्तः स्युः। ओ तत्र भवान् एतस्मात् प्रदेशात् आगतवान् इत्यादिकं वदति। तर्हि तत्र भवान् इत्यत्र कः अर्थः सः भवान् इत्यर्थे तत्र इति प्रयोगः। इत्युक्ते तत्र तस्प्रत्ययः ततः भवान् ततो भवान् तत्र भवान् इति प्रयोगद्वयम्। एतद्वयमपि तत्र कस्मिन् अर्थे भवन्ति तत्र प्रथमार्थे तत्र प्रयोगः कृतः। वस्तुतः ततः इति पंचमी तत्र इति सप्तमी। परन्तु अत्र विशेषनियमः किं ततः इति प्रथमार्थे तत्र इत्यपि प्रथमार्थे। एवमेव अग्रे पश्यतु। तं भवन्तम् इत्यर्थे द्वितीया। तं भवन्तम् इत्यर्थे ततो भवन्तं तत्र भवन्तम् इति प्रयोगः भवति। एवं सर्वविभक्तिषु एतस्य प्रयोगः भवति। तेन भवता इत्यर्थे ततः भवता तत्र भवता इति प्रयोगः भवति। तस्मै भवते इत्यर्थे ततः भवते तत्र भवते इति प्रयोगः भवति। तस्य भवतः इत्यर्थे ततः भवतः तत्र भवतः इति प्रयोगः भवति। तस्मिन् भवति इत्यर्थे सप्तमी ततः भवति तत्र भवति इत्यपि प्रयोगः भवति। इति सर्वासु विभक्तिषु एतयोः द्वयोः प्रत्ययोः तसिल् अनन्तरं तत्र त्रल् एतयोः द्वयोः प्रत्ययोः प्रयोगः भवति विशिष्टसन्दर्भेषु इत्यर्थः। एवं दीर्घायुः देवानां प्रियः आयुष्मान् देवानां प्रियः इति निन्दा अस्ति। देवानां प्रियः इति प्रशंसा नास्ति। मूर्खः इत्यर्थः। देवानां प्रियः मूर्खः। एवं दीर्घायुः दीर्घायुः इति भवति। स दीर्घायुः इत्यर्थे ततः दीर्घायुः तत्र दीर्घायुः इति प्रयोगः भवति। एवं सर्वासु विभक्तिषु भवति। एवं तत्र देवानां प्रियः ततः देवानां प्रियः इत्यपि प्रयोगः अस्ति। आयुष्मान् इत्यत्रापि एवमस्ति। आयुष्मान् इति स आयुष्मान् इत्यर्थे ततो आयुष्मान् तत्र आयुष्मान् इति प्रयोगः भवति। एते सर्वे विशिष्टप्रयोगाः भाषायाः सौन्दर्यमस्ति। एतत् तदेकैकस्याः भाषायाः
एकैका शैली भवति प्रयोगस्य, तर्हि तदस्ति एतत्। तर्हि तत्र एतावदुक्त्वा अग्रे गच्छामः। अग्रिमं सूत्रं सर्वैकान्य किं यत्ततः काले दा इति अग्रिमं सूत्रम्। तत्र किमस्ति? सर्वैकान्य, सर्व एक अन्य किं यत् तत् इति। सर्वश्च एकश्च अन्यश्च किंच यच्च तच्च सर्वैकान्य किं यत् तत् इति। तस्मात् इत्यर्थे सर्व ऐकान्य किं यत् ततः इति पंचम्यन्तरूपम्। एतेभ्यः शब्देभ्यः सर्व एक अन्य किं यत् तत् एतेभ्यः सप्तम्याः इति अनुवर्तते। सप्तम्याः इति अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकादीनि सर्वं यथा। तत्र एवमस्ति। सप्तम्यन्तेभ्यः कालार्थेभ्यः कालवाचकार्थः यत्र भवति, सप्तम्यन्तेभ्यः कालार्थेभ्यः स्वार्थे दा इति प्रत्ययः स्यात्। दा इति विधेयांशः। कालार्थे दा प्रत्ययः भवति। कालसूचनं यत्र भवति तत्र भवन्तः जानन्ति एतत् नवीनं किमपि नास्ति। सर्वदा, एकदा, अन्यदा, यदा, कदा, तदा इत्यादि शब्दाः सर्वे सुपरिचिताः शब्दाः। कालार्थे एतेषां शब्दानां प्रयोगः भवति। सर्वदा वृष्टिः अस्ति केरले इति प्रयोगः कालवाचकः। सर्वदा भवति। नागपुरे तु एकदा वृष्टिः भवति। तर्हि एकदा इति शब्दस्य प्रयोगः आगतः। तर्हि एवमेव अन्यदा, यदा, कदा इत्यादि शब्दाः। सूत्रार्थः स्पष्टः? सूत्रार्थः स्पष्टः जातः। तत्र सप्तम्यन्तेभ्यः कालार्थेभ्यः स्वार्थे दा स्यात् इत्यर्थः। दा स्यात्। सर्वस्मिन् काले इत्यर्थे सदा इति प्रयोगः। पश्यतु, सर्वशब्दस्य तत्र सर्वस्मिन् काले इत्यर्थे सर्वशब्दस्य स इति आदेशः भवति। सर्वस्य सो अन्यतरस्यां दि इति तत्र एकं सूत्रं। सर्वस्य सो अन्यतरस्यां दि। दा इति प्रत्यये परे, दकारादि प्रत्यये परे सर्वस्य किं भवति? विकल्पेन स इति आदेशः भवति। सर्वस्य सः अन्यतरस्यां दि इति सूत्रम्। तर्हि विकल्पेन तत्र सर्वशब्दस्य किं भवति? सकारादेशः भवति। तर्हि स सर्वदा, सर्वस्मिन् इत्यर्थे सर्वदा। तत्र विकल्पेन सर्वशब्दस्य स्थाने स इति आदेशः। तर्हि स दा, सदा इति रूपं भवति। सदा इति रूपमेकम्। यदि तत्र सकारादेशः न भवति चेत् सर्वशब्दः सर्वशब्दात् दा इति सर्वदा इति भवति। एते सर्वे अव्ययशब्दाः। तेन कारणेन अव्ययादाप्सुकः इति तत्र सुपवृत्तेस्य लोपः भवति। सर्वदा भवति।
एकस्मिन् काले, एकस्मिन् काले इत्यर्थे एक शब्दात् द, एकदा, एक शब्दात् द भवति चेत् एकदा। अन्यदा, अन्यस्मिन् काले, अन्यस्मिन् काले इत्यर्थे अन्य शब्दात् द, अन्यदा। पुनः किमस्ति? यस्मिन् काले इत्यर्थे यदा, यत्। यस्मिन् काले यत् दा, तत्र यत् दा इति भवति चेत् भवन्तः जानन्ति त्यदादीनामः इति सूत्रेण तत्र अकारः भवति, पररूप एकादेशः भवति। य दा यदा। कदा, कस्मिन् काले इत्यर्थे किं शब्दात्, किं शब्दस्य क आदेशः भवति, कदा कदा। तस्मिन् काले इत्यर्थे, इत्यर्थे तस्मिन् काले इत्यर्थे तदा, तच्छब्दः दा प्रत्ययः त्यदादीनामः इति अकारान्त अत्वं पररूपत्वं तदा इति भवति। काले इति सूत्रे किमर्थं प्रयोगः कृतः? काले इति दलप्रयोजनं प्रतिपादयति। काले किम् इति अस्ति। काले किम् इत्यस्य उत्तरं, तस्य प्रत्युदाहरणं, यत्र देशवाचकः भवति कालवाचकत्वं नास्ति तर्हि तत्र अयं दा इति प्रत्ययः न भवति। पश्यतु, सर्वत्र देशे तत्र किमस्ति? कालार्थकत्वं नास्ति, कालवाचकत्वं नास्ति। यत्र कालवाचकत्वं नास्ति तत्र किं न भवति? कालवाचकत्वं यत्र न भवति तत्र किं? दा इति आदेशः न भवति, दा इति आदेशः न भवति। तत्र तु केवलं त्रल्लेव भवति। तेन कारणेन तत्र सर्वत्र, सर्वत्र देशे इति, सर्वस्मिन् इति तत्रापि अर्थः, सर्वस्मिन् देशे इति अर्थः। सर्वस्मिन् देशे इत्यर्थः सर्वदा देशे इति प्रयोगः न भवति, सर्वदा देशे इति प्रयोगः न भवति। सर्वदा इति कालवाचकत्वमेव तत्र अस्ति, देशवाचकत्वं वा स्थानवाचकत्वं वा तत्र नास्ति। तेन कारणेन तत्र तु सर्वत्र इत्येव प्रयोगः। इदमोर् हिल् इति अग्रिमं सूत्रम्। रिल्, ह्रिल्, रिल् इति तत्र ऋ हि लृ, ऋ ए तत्र एवं तत्र प्रत्ययः अस्ति। रिल्, रिल् इति प्रत्ययः अस्ति। इदमोर् हिल्, इदमोर् हिल्, रिल् इति प्रत्ययः। रिल् रेफेन आरम्भः। काले इति अनुवर्तते, सप्तम्याः इति अनुवर्तते। यथा पूर्वं तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्यादिकं भवति। तत्र एवमस्ति। तत्र किमस्ति पुनः सूत्रार्थः तत्र कौमुद्यामेव अस्ति। सप्तम्यन्तात् काले इत्येव, सप्तम्यन्तात् काले कालवाचकत्वं यत्र भवति, कालवाचकत्वं यत्र भवति, सप्तम्यन्तात् काले वाच्ये इदमः ऋल् इति, इदमः ऋल् इति प्रथमः इदं शब्दात् ऋल् इति प्रत्ययः स्यात्। इदं शब्दात् ऋल् प्रत्ययः भवति। एतेतौ रथोः इति सूत्रं वयं पूर्वं पठितवन्तः। तदर्थमेव र कृतमस्ति अत्र आरम्भे।
कारण तस्य सूत्रस्य प्रवृत्ति अत्र अस्ति। पश्यतु, एतेतौ रथोः इति सूत्रेण तत्र एतादेशः भवति। इदं शब्दस्य स्थाने एतादेशः भवति। तर्हि हस्य अपवादः, पूर्वं हकारः उक्तः वाह च इति, तस्य अपवादः एषः। अस्मिन् काले इत्यर्थे, अस्मिन् काले इत्यर्थे किं रूपं भवति? एतर्हि, एतर्हि इति प्रयोगः। अस्मिन् काले इत्यर्थे एतर्हि इति प्रयोगः अस्ति। बहु न्यूनप्रयोगः दृश्यते तस्य, एतर्हि इति। कथं भवति रूपम्? एतत् शब्दः, एतत् शब्दात् इदं शब्दः, इदं शब्दात् र्हिल् इति प्रत्ययः एतस्मिन् इत्यर्थे। अस्मिन् काले, अस्मिन् काले इत्यर्थे इदं शब्दात् ऋल् इति प्रत्ययः। ऋल् इत्यत्र लकारः इत् अस्ति। लकार इत् ग्रहणेन अनुदात्तमिति लिति इति सूत्रमस्ति। इदं र्हि, इदं शब्दस्य स्थाने एतौ तौ रथोः इति सूत्रेण एत इति आदेशः। तर्हि एत र्हि इति भवति। एतैतौ रथोः इति सूत्रं, तेन सूत्रेण एतर्हि इति रूपं भवति। एतर्हि। तावदेव अस्ति तत्र वक्तव्यम्। काले इति नियमः अत्रापि अस्ति। काले इति कालवाच्यं भवति चेदेव ऋ भवति, अन्यथा न भवति। यदा किम् इत्यस्य उदाहरणं तत्र काले किम् इत्यस्य उदाहरणं तत्र प्रत्युदाहरणं दत्तं। यदा इह देशे इति अस्ति। पश्यतु, एतर्हि देशे इति प्रयोगः न भवति, तत्र इदं शब्दात् हा भवति। हा भूत्वा इह इति प्रयोगः भवति। इह, इदं शब्दात् ह प्रत्यये इह देशे इति प्रयोगः भवति। न तु एतर्हि देशे इति। कालवाचके एव अयं नियमः भवति। अग्रिमं सूत्रम् अधुना इति सूत्रम्। इदमः इति अनुवर्तते, काले इति अनुवर्तते, सप्तम्याः इति अनुवर्तते। इदमः काले सप्तम्याः इति। वस्तुतः भवन्तः अधुना इति सर्वदा प्रयोगं कुर्वन्ति। अधुना इत्यस्य एक वैशिष्ट्यं नाम अधुना इति प्रत्ययमात्रः शब्दः अस्ति। अधुना इति प्रत्ययः, अधुना इति एकः प्रत्ययः भवति। तत्र निपातनमस्ति, तत् वस्तुतः निपातितः शब्दः। कथमस्ति इत्युक्ते इदं शब्दात् अधुना इति प्रत्ययः भवति। इदं शब्दात् इदमः सप्तम्यन्तात् कालवाचिनः स्वार्थे अधुना प्रत्ययः स्यात्। पश्यतु कथं भवति इति। इदमः इष्यु भवति। इदमः इष् भवति चेत् इ इत्येव अवशिष्यते। इ इति प्रकृति, अधुना इति प्रत्ययः। इ इति प्रकृति, अधुना इति प्रत्ययः, प्रातिपदिकं प्रत्ययः। तत्र किं भवति? यस्येति च इति सूत्रेण इकारस्य लोपः भवति। कारण तत्र प्रातिपदिकं केवलम् इवर्णमात्रमस्ति। प्रातिपदिकम् इवर्णमात्रमस्ति। तत्र किमस्ति? अधुना इति तत्र प्रत्ययः परे अस्ति। तेन कारणेन यस्येति च इति सूत्रेण इकारस्य लोपः भवति। इकारस्य लोपः भवति चेत् अवशिष्यते किम्? अधुना इति अवशिष्यते। तस्मादेव उच्यते अधुना इति शब्दः प्रत्ययमात्रशब्दः। तत्र वस्तुतः प्रकृतिरेव नास्ति। प्रकृतिपूर्णं लुप्तः अस्ति। केवलं अ इति अस्ति।
अधुना इति वयं वदामः खलु, तदेवं तस्य शब्दस्य निष्पत्तिः एवं भवति, अधुना इति। तर्हि इदमः सप्तम्यन्तात् कालवाचिनः, कालवाचित्वमस्ति, समयसूचना अस्ति तत्रापि। अधुना इदानीन्तनसमये, अस्मिन् काले इत्यर्थे अधुना इति प्रयोगः भवति, अस्मिन् काले इति। इदमः सप्तम्यन्तात् कालवाचिनः स्वार्थे अधुना प्रत्ययः स्यात्, अधुना प्रत्ययः स्यात्। तत्र इष् अर्थात् इदं शब्दस्य स्थाने इष् इति आदेशः भवति, इदं शब्दस्य स्थाने इष् इति आदेशः भवति। यस्य इति च इति तत्र लोपः भवति, तदनन्तरम् अधुना इति रूपं भवति। तस्मिन्नेव अर्थे दानीम् इति प्रत्ययः अपि भवति। दानीं च भवन्तः जानन्ति, इदानीम् इति प्रयोगः। इदानीम् इदानीम् इति प्रयोगः कथं भवति? इदमः सप्तम्यन्तात् कालवाचिनः स्वार्थे दानीं प्रत्ययः स्यात् इति सूत्रार्थः। समानं, पूर्वं यदुक्तं तत्सर्वम् अत्रापि समानमस्ति। इदमः काले सप्तम्याः इति सर्वम् अत्रापि अनुवर्तते। तस्मात् सूत्रार्थः किं भवति? इदमः सप्तम्यन्तात् कालवाचिनः स्वार्थे दानीम् इति च प्रत्ययः स्यात् इत्यर्थः मनोरमायाम् अस्ति। पश्यतु, इदमः सप्तम्यन्तात् कालवाचिनः स्वार्थे दानीम् इति च प्रत्ययः स्यात् इत्यर्थः। इदं शब्दात् दानीं प्रत्ययः, इदं शब्दात् दानीम् इति प्रत्ययः भवति। इदं ङि, तर्हि इदानीम् इति, इदानीम् इति रूपं भवति। इदानीम् इति रूपं। तदोदाच, तदोदाच इति अग्रिमं सूत्रम्। तदोदाच, तदा तदानीम्, तत्र सप्तम्यन्तात् कालप्रवृत्तेः तच्छब्दात् दा प्रत्ययः स्यात्, दानीं प्रत्ययश्च स्यात् इत्यर्थः। तत्र तदा इति दा करोति, पुनः तदा इति दा वचनम् अनर्थकम् इति पूर्वम् आचार्यः वदति। किमर्थम् इत्युक्ते धातु पूर्वमपि उक्तमस्ति, ततः अपि कर्तुं शक्यमासीत्, ततः परम् अस्मिन् सूत्रे दावचनस्य आवश्यकता नास्ति। तदोदाच इति दा इति पूर्वम् उक्तमस्ति, तर्हि दा इति ततः अनुवर्तनं कर्तुं शक्यते, परन्तु तत्र पुनः कृतम् इति आचार्यः तदेव तत्र वार्तिककारः वदति, तदो दा वचनम् अनर्थकं विहितत्वात्, विहितत्वात् इति तत्र वार्तिककारस्य विमतत्वं दर्शयति। दा प्रत्ययस्य विधानम् अनावश्यकम् अस्ति। किमर्थं? सर्वैकान्य किं यत् ततः काले दा इति सूत्रे दा इति उक्तमस्ति, ततः कार्यं भवितुं शक्नोति स्म। तर्हि परन्तु अत्र आचार्यः पुनः कृतवान् इति किञ्चित् वार्तिककारस्य विप्रतिपत्तिं तत्र दर्शयति। अस्तु नाम, तर्हि समानार्थः अत्रापि एवं सर्वं पूर्वोक्तं तदेव। तत्र किं भवति? सूत्रार्थः कथं भवति? सप्तम्यन्तात् कालप्रवृत्तेः तच्छब्दात् दा प्रत्ययः
दानीं प्रत्ययश्च स्यात् इत्यर्थः। सप्तम्यन्तात् कालवृत्तेः तच्छब्दात् दा प्रत्ययः दानीं प्रत्ययश्च स्यात् इत्यर्थः। तेन रूपद्वयं किं किं तदा इति रूपं भवति, तदानीम् इति रूपं भवति। तस्मिन् इत्यर्थे तस्मिन् काले इत्यर्थे तच्छब्दः तच्छब्दात् दा इति भवति। तच्छब्दात् दा तदादीनामः इति अत्वं पररूपत्वं। तर्हि ता दा तदा इति रूपं काले इत्यर्थे तदा इति प्रयोगः, प्रसिद्धः प्रयोगः। तद्वत् किमस्ति अग्रिमं दानीं प्रत्ययः भवति तदानीम् इति रूपं। दानीं प्रत्ययः भवति चेत् तच्छब्दात् दानीं प्रत्ययः भवति चेत् तदानीम् इति रूपं भवति। एवं तदा तदानीम् इति रूपद्वयं तत्र उक्तम्। अनद्यतनेर्हिल् अन्यतरस्याम् इति अग्रिमं सूत्रम्। अनद्यतने रिल् अन्यतरस्याम् इति अनद्यतनकालवृत्तिभ्यः। अद्यतनं नास्ति, किञ्चित् पूर्वम्। अनद्यतनं नाम ह्यः रात्रौ 12वादनतः पूर्वम् इत्यर्थः अनद्यतनम्। इदानीं गतरात्रि 12वादनतः इदानीं यत् चलति तद् अद्यतनं चलति। अनद्यतनं नाम ह्यस्तनविषयः। यदि ह्यस्तनविषयत्वे वाच्ये अनद्यतने वाच्ये किं भवति? अनद्यतने वाच्ये तत्र किं भवति? तत्र अनुवृत्तिः पश्यतु, काले इति अनुवृत्तिः अस्ति, सप्तम्याः इति अनुवृत्तिः अस्ति, किम् इति सर्वनामबहुभ्यः इति अनुवृत्तिः अस्ति। किं सर्वनामबहुभ्यः इति सर्वम् अनुवृत्तिः। एतत् सर्वं मिलित्वा सूत्रार्थः भवति। अनद्यतन कालवृत्तिभ्यः किमादिभ्यः सप्तम्यन्तेभ्यः र्हिल् प्रत्ययः वा स्यात् इत्यर्थः। अनद्यतन कालवृत्तिभ्यः किमादिभ्यः सप्तम्यन्तेभ्यः र्हिल् प्रत्ययः वा स्यात् विकल्पेन स्यात् इत्यर्थः। तर्हि सूत्रार्थः स्पष्टः। अनद्यतन कालवृत्ति भवति। किमादि तद्वयं जानीमः। किं सर्वनामभूः सप्तम्यन्तेभ्यः इत्युक्ते कस्मिन्। कस्मिन् इत्यर्थे कर्हि इति विकल्पेन भवति। कर्हि कर्हिचित् इत्यादि प्रयोगः श्रुतः स्यात्। कर्हिचित् कदाचित् इत्यर्थे कर्हिचित् इति काव्येषु दृश्यते। कर्हिचित् कर्हि इत्युक्ते कदा इत्यर्थः। किं शब्दः? किं शब्दाद् र्हिल् लकारस्य संज्ञालोपः। किं शब्दस्य का आदेशः? कर्हि। किमः कः का आदेशः? कर्हि इति रूपं भवति। अन्यथा दा आदेशः भूत्वा कदा इति रूपं भवति। यत् शब्दः यच्छब्दात् किं भवति? यस्मिन् काले इति। तद् पूर्वं यत् जातं तस्मिन् अर्थे अनद्यतने अर्थे यच्छब्दात् र्हिल् तदादीनामः पररूपत्वम् इति कृत्वा या भवति। यत् इत्यस्य स्थाने या भवति। यर्हि यर्हि इति रूपं भवति विकल्पेन। अन्यथा यदा। एवं तस्मिन् काले इत्यर्थे तच्छब्दाद् र्हिल् भवति चेत् तर्हि विकल्प तदा।
एतस्मिन् काले इत्यर्थे एतर्हि एतर्हि इति शब्दः, एतर्हि इति शब्दः। एवम् एतानि रूपाणि भवन्ति। अनद्यतनेर्हिल अन्यतरस्याम्। यदा अग्रिमं सूत्रं किञ्चित् दीर्घं सूत्रमस्ति, तद् इदानीम् अस्माकं समयः अपि समाप्तः। श्वः वयम् एतं प्रकरणं समापयामः। इत्युक्ते प्राग्दिशीय प्रकरणं श्वः समाप्तं भवति। प्रागिवीय प्रकरणम् इति एकं प्रकरणमस्ति, स्वार्थिक प्रकरणम् इति द्वितीयं प्रकरणमस्ति। एतत् प्रकरणद्वयेन तद्धित प्रकरणम् इति समाप्तं भवति। पुस्तके अग्रे किञ्चिदेक लघु प्रकरणमपि अस्ति, तद् दिरुक्त प्रकरणम् इति, परन्तु ततः तद्धितस्य भागः नास्ति। तद्धित प्रकरणं तत्र समाप्तं भवति। इतोपि 70 अधिक 100 सूत्राणि भवन्ति सामान्यतः।